अनुदात्तत्वं भवति तर्हि इडागमनिषेधः, अनुदात्तत्वं नास्ति तर्हि निषेधो नास्ति, प्रवर्तते इडागमः। तदेव नियमः खलु। इदानीं नियमः कः? चित्ते सत्यारभ्यमानः विधिः नियमः। चित्ते सति लिटि एव अनिटः इति नास्ति। लिटि एव अनिटः इत्युच्यते तर्हि अन्यत्र प्रत्यये सेटः भवन्ति इति विपरीतार्थः स्यात्। लिटि एव अनिटः नाम लिटिपार्थः एव एते अनिटः इत्युक्ते अन्यस्मिन् प्रत्यये सति सेटः इति विपरीतार्थः। विपरीतनियमः एवं न भवति इति न्यासे उच्यते। न्यासे अद्य अस्माभिः दृश्यते अत्र नियमः उभयथा सम्भवति। क्रादयः एव लिटि अनिटः इति एकः नियमः, क्रादयः लिट्येव अनिटः इति अन्यः नियमः। क्रादयः एव लिटि इत्युक्ते लिटि प्रत्यये परे सर्वेषां धातूनां निरागमः प्राप्नोति, तत्र क्रादीनां निषेधः उच्यते, अन्येषां निषेधो नास्ति। क्रादयः एव लिटि अनिटः इति नाम एवकारसङ्गत्या तथा अनुत्वा क्रादयः लिट्येव अनिटः इति यदा वदामः, भवतीभिः उक्तरीत्या क्रादयः लिट्येव अनिटः इत्युच्यते तर्हि किं भवति? क्रादीनाम् अन्यस्मिन् प्रत्यये सति निषेधः न स्यात्। ततः एवं विपरीतनियमः मा भूत्। एवं विपरीतनियमः एव अङ्गीक्रियताम् इत्युक्ते कृतलब्धक्रीतकुशलाः इति कृता इति भ्रूत इति निर्देशः सूत्रकाराणां सन्ति। तत्र कृत भृत इत्यत्र तप्रत्ययः अस्ति। लिटि अन्यः लिडन्यः प्रत्ययः तप्रत्ययः। अतः तस्मिन् प्रत्यये इटः अदर्शनात् अत्र विपरीतनियमः न स्वीकर्तव्यः। क्रादयः एव लिटि अनिटः इति स्वीकर्तव्यं। लिटि क्रादयः एव एवं नाम क्रादयः एव लिटि अनिटः भवन्ति। क्रादयः एव लिटि अनिटः, न तु क्रादयः लिट्येव अनिटः इति। क्रादयः लिट्येव अनिटः इति विपरीतनियमः। एवं विपरीतनियमः न स्वीकर्तव्यः इति न्यासमूले एव आगच्छति। अद्यैव वयं तं विचारं द्रक्ष्यामः। मध्ये अन्ये विचाराः सन्ति न्यासे। अद्य अस्माभिः दृश्यमानः एव विचारः। अन्यथा सेटः सेटः अचां बालादित्वाभावात् प्राप्तिः नास्ति। लिटि बालादित्वं कुत्र वर्तते इत्युक्ते स्थलेषु वर्तते। तत् कक्षायां दृष्टं। मध्यमपुरुषेषु उत्तमद्विवचने च उत्तमद्विवचने बहुवचने च एवं नाम तत्रैव प्राप्तिः। अन्यत्र बालादित्वाभावात् नास्ति। परस्मैपदे आत्मनेपदे तर्हि तासि वहिमहि। भवतु इदानीं काशिकामूलम् अन्ते पञ्चद्वयम् अवशिष्टमस्ति। तद् दृष्ट्वा वयं ज्ञातये प्रेषयामः। आमां सङ्ग्रहतः एकवारं पठ्यताम्। एवं
इत्यादिषु सर्वत्रापि इडागमः अस्ति क्रादित्वाभावात् इडनिषेधो नास्ति। स्पष्टं खलु एतावत्पर्यन्तं? प्रश्नः अस्ति वा कुत्रापि? एकाचोपदेशान्तात् इत्यनेन नास्ति। अत्र उभयम् अन्यत् कृ भ्रू इति त्रयाणां धातूनाम् एकाचोपदेशान्तात् सूत्रेण भ्रू इत्यनेन वृङ् वृङ् इति धातुद्वयं गृह्यते। अस्य धातुद्वयस्य श्रुकः किति इत्यनेन निषेधः सिद्ध्यति। एकाचोपदेशान्तात् इत्यनेन न। अतः सूत्रद्वयम् तत्र उक्तम्। अतः एकाचोपदेशान्तात् सूत्रेण वृङ्धातुविषये इडागमनिषेधः वक्तुं न शक्यते। अतः श्रुकः किति इति सूत्रेण किमुच्यते? कित् प्रत्यये परे धातोः बलात् प्रत्ययस्य इडागमो न भवति इति उच्यते। स्पष्टं वा? श्रुकः इति लुबन्तधातुः। अयं विचारः न्यासस्य मूले एव स्पष्टीकृतः। अत्र प्रकृत्याश्रयः निषेधः एकः, प्रत्ययाश्रयः निषेधः एकः। प्रकृत्याश्रयः नाम एकाचोपदेशान्तात् सूत्रेण सिद्धः निषेधः। प्रत्ययाश्रयः नाम श्रुकः किति इति सूत्रेण निषिद्धः निषेधः। एतत् सूत्रद्वयेन निषेधः सिद्ध्यति इति कृत्वा एवं निषेधे सिद्धे पुनरयम् आरम्भः नियमः। कः नियमः? क्रालयः एव लिटि अनिकः भवन्ति। नाम धातुपाठे यावन्तः 2000 धातवः पठिताः तेषां धातूनां मध्ये अत्र उक्ताः 8 धातवः अनिकः भवन्ति। अत्र उक्ताः 8 धातव एव अनिकः भवन्ति लिटि प्रत्यये परे। एतद् अष्टधातून् विहाय अन्ये धातवः सेटः भवन्ति। कः अन्यः धातुः? भिदधातुः, लुधातुः। तत्र उभयत्रापि इडागमः अस्ति। बिभिदिव लुलुबिवा इत्यत्र इडागमस्य दृश्यते। अन्तात्तोपदेशानाम् अत्र प्रकृत्याश्रयः प्रतिषेधः। एवं प्रत्याश्रयः नियमः। एतावत्पर्यन्तं कुत्र साधितम्? आर्धधातुकप्रत्यये परे सर्वत्र साधितं। वृङ् विषये तावत् कित् प्रत्यये परे साधितं। कित् प्रत्यये परे श्रुकः किति इति सूत्रेण निषेधः सिद्ध्यति। अकित् प्रत्यये सति किं भवति इति प्रश्नः। वृङ् धातोः यदा अकित् लिट् प्रत्ययः भवति तदा किं भवति? अकित् लिट् प्रत्ययः कुत्र अस्ति इत्युक्ते मध्यमविषयकवचने अकित् लिट् प्रत्ययः। विधातुः लिट्, तस्य स्थाने सिप्, सिपस्थाने थल्। सिपस्थाने थल् आगतः इति कृत्वा थल् अपि पित् भवति। यः पित् भवति सः किं न भवति? असंयोगा लिट् इति सूत्रेण किमुच्यते? अपित् सार्वधातुकं किद्वत् स्यात्? असंयोगा लिट् इति असंयोगात् परः अपित् लिट् कित् स्यात् इति सूत्रार्थः। असंयोगात् परः अपित् लिट् कित् भवति। इदानीम् अत्र थल् तावत् कित् लिट् एव अस्ति इति कृत्वा अयं कित् नास्ति। पित् सिपः स्थाने थल् आगतः, अतः सिपि विद्यमानपित्तं स्थानिवद्भावेन थलि अतिदिश्यते। एवञ्च थल् प्रत्ययः कित् जातः, पित् जातः। अयं पित् जातः इति कृत्वा अत्र कित्वं न भवति। कित्वं न भवति इति कृत्वा श्रुकः किति इति सूत्रेण निषेधः न सिद्ध्यति। तर्हि वृङ् धातोः थलि किं रूपं भवति इति प्रश्नः। यतः इडागमः न निषिध्यते केनापि सूत्रेण थल् विषये,
वामं प्रत्ययविषये तावत् कित्वात् असंयोगालिङ् इति सिद्ध्यति कित्वात्, परन्तु नाम कित्वम् अस्ति इति कृत्वा श्लोकं किम् इति सूत्रे निर्निषेधः सिद्ध्यति। तर्हि तावत् कित्वमपि नास्ति इति कृत्वा प्रत्ययाश्रयः निषेधः इत्यपि वक्तुं न शक्यते। उदात्तत्वात् प्रकृत्याश्रयः निषेधः अस्ति इत्यपि वक्तुं न शक्यते। एवञ्च वृन्धातुविषये थलि किं रूपं भवति, इडागमः भवति वा न भवति वा इत्युक्ते ववर्थेति निपातना व्यवस्था। नाम बभूथ आतथन्त जगृम्भ ववर्थेति निगमे इति सूत्रमेकमस्ति। तस्मिन् सूत्रे ववर्था इति निपातितं। तत्र निगमे वेदे ववर्था इति निपातनात् लोके इडागमः भवति इति ज्ञायते। निपातनात् नाम ववर्थेति निपातनात् व्यवस्था। ववर्थेति वेदे निगमे निपातनात् व्यवस्था नियमः। नाम लोके इडागमः भवति इति ज्ञायते। वेदे इडभावः निपातितः। बभूथ आतथन्त जगृम्भ ववर्था इति रूपाणि, इमानि रूपाणि इडभावत्वेन वेदे निपात्यन्ते। वेदे ववर्था इति निपात्यते इति कृत्वा लोके किं भवति, इडागमः भवति। अतः अनेन निपातनेन अयं थल् प्रत्यये इडागमः भवति इति ज्ञायते, निपातनेन ज्ञायते। अयं विचारः स्पष्टं न्यासे वर्तते। वयं न्यास अद्यैव न्यासेपि द्रष्टुं शक्नुमः। विनोहि थली ववर्थेति निपातना व्यवस्था। व्यवस्था प्रकृते ज्ञानम्। एवं लोके इडागमः भवत्येव इति ज्ञानम्। प्राप्नोति यैत् प्राप्नोति। इदानीं स्तुद्रुषु इति चेत् एतेषां चतुर्णां धातूनां थलि किं रूपं भवति इति विशिष्य आशङ्का। थलि विशिष्य आशङ्कम् इत्युक्ते थलि इडागमस्य नाम नियमः इति वक्तुं नाम निषेधः अस्ति इति वक्तुं न शक्यते। अतः आशक्यते थलि इडागमः प्राप्नोति। कथं प्राप्नोति एतेषां धातूनाम् इत्युक्ते उतो भारद्वाजस्य इति नियमेन अतस्तास्तर्थव्यन्तो नित्यमिति अन्यनियमः तत्र उच्यते। तेन नियमेन थलि इडागमः प्राप्नोति। सोऽपि नियमः अत्र पाठात् बाध्यते। नाम सोऽपि इडागमः अस्मिन् सूत्रे पाठात् बाध्यते। उभयमपि नाम प्रथमं तावत् प्रथमचतुर्णां धातूनां नियमत्वम् अङ्गीकृत्य किं साधितम्, एतेषां धातूनामेव अनित्वम् अन्येषां धातूनां सेक्त्वम् इति लब्धम्। यदि इमे स्तुद्रु इत्यादयः चत्वारः न पठ्यन्ते तदा एतेषामपि सेक्त्वं स्यात्। अतः तस्य वारणाय अत्र पाठः क्रियते। नाम पूर्वम् उक्तस्य नियमस्य अपवादत्वेन अत्र पुनः पाठः क्रियते। एकं। द्वितीयं किम्, उतो भारद्वाजस्य इत्यपि नियमं बाधते। उतो भारद्वाजस्य इत्यनेन किम् उच्यते, रुदन्तधातोः भारद्वाजस्य मते इडागमः न भवति, अन्यस्य धातोः इडागमः भवति इत्यर्थः। इदानीं स्तुद्रुष्टु इत्येते धातवः रुदन्ताः न भवन्ति इति कृत्वा तत्र नाम अत्र इडागमः भवति इति नाम पक्षान्तरेण अत्र भारद्वाजनियमेन ज्ञायते। एवञ्च अत्र भारद्वाजनियमः अपि बाध्यते, एवम् अत्र क्रादिनियमः अपि बाध्यते स्तुद्रुषु इति धातूनां थल् विषये। अतः कथञ्चिदपि अत्र इडागमः न भवति। तुष्टोथ, तुद्रोथ, शुश्रोथ, शुश्रोथ इत्येव भवन्ति। नियमद्वयमपि अत्र न भवति।
प्राप्नोति भारद्वाजमते प्राप्नोति अन्यस्मिन् मते न प्राप्नोति भारद्वाज अत्र इदानीं भारद्वाजनियममपि प्रबाध्य तद्विषये ईडागमः कथञ्चिदपि न भवति। भारद्वाजनियमेषु किं लभ्यते वमप्रत्ययविषये ईडागमः भवति न भवति इति विकल्पः भवति। तद्विषये तु भारद्वाजमते अपि ईडागमः न भवति। वामप्रत्ययविषये एव विकल्पः स्तुतृश्रु इति धातूनां चतुर्णां धातूनां वामप्रत्ययविषये ईडागमः विकल्पेन भवति। थल् प्रत्यये तु ईडागमः नित्यमेव न भवति। भारद्वाजस्य इति नियमात् यः इति प्राप्नोति इति भारद्वाजस्य इति नियमद्वारा यः ईडागमः प्राप्नोति सः अपि अनेन बाध्यते। अनेन पाठेन बाध्यते। नेष्यते इत्युक्तौ इष्टिः कथम् इत्युक्ते प्रथमं निषेधकाण्डस्य पाठनमेव इति समाधानम्। इष्टोऽथ इति सिद्धिरेव प्रथमं निषेधकाण्डस्य प्रयोजनम्। स्पष्टं वा? अस्माकम् आरम्भः तस्मादेव जातः। निषेधकाण्डस्य आरम्भः किमर्थः इत्युक्ते अजस्तास्वत्थल्यन्तो नित्यं हितो भारद्वाजस्य इति किञ्चित् उदात्तत्वविषयेपि तत्र ईडागमनिषेधः उच्यते। अजस्तास्वत्थल्यनितो नित्यम् अग्रे तत् सूत्रम् आगच्छति। अजः अजन्तः यः धातुः अजन्तः यः धातुः तासो नित्यानित् अजः तास्वत् तासो नित्यानित् अजस्तास्वत् थलि अनि थलि तास्वत् नित्यं यः अनित् धातुः वर्तते सः थलि ईडागमं न लभते इति निषेधः। यदि तासो नित्यानिट् भवति तर्हि थल्यपि ईडागमो न भवति। तासो सः अनिट् भवेत् तदा थल्यपि इट् न भवति। अचः अजन्तधातुः भवति तर्हि अचः तास्वत् थलि अनिटो नित्यं तस्य अनन्तरसूत्रं ऋतो भारद्वाजस्य इति सूत्रं। ऋतो भारद्वाजस्य इति सूत्रं किं कथयति? अचः तास्वत् अजन्तधातुः भवति तर्हि यदि सः धातुः तास् प्रत्यये परे नित्यानि भवति तदा थल्यपि ईडागमो न भवति इति उत्सर्गसूत्रं। तस्य अपवादसूत्रं किमस्ति? ऋतो भारद्वाजस्य भारद्वाजाचार्यमते तासो नित्यानिट् यः रुदन्तधातुः सः रुदन्तधातुरेव थलि इटं न लभते। यदि तासो नित्यानिट् अनुदन्तधातुः यदि कश्चिदस्ति तदा थलि इडं लभते एव, निषेधो नास्ति भारद्वाजमते। उत्सर्गतया अचस्तास्वत्थल्यनितो नित्यमिति सूत्रेण यः यः धातुः तासो नित्यानिट् वर्तते स सर्वोऽपि धातुः थलि अनिट् भवति, नाम इडं न लभते इति अचस्तास्वत्थल्यनितो नित्यम् इत्यस्य अर्थः। अनन्तरं किं सूत्रमस्ति? ऋतो भारद्वाजस्य। यदि सः धातुः नाम भारद्वाजः किं मन्यते इत्युक्ते भारद्वाजः आचार्यः तासो नित्यानिट् धातुः भवति चेदपि यदि सः रुदन्तः भवति चेदेव थलि अनिट् भवति। रुदन्तः भवति चेदेव अनिट् भवति इति कथनेन किं लभ्यते? अनुदन्तः भवति तर्हि सः सेट् भवति। तासो नित्यानिट् भवति चेदपि सः अनुदन्तः भवति तर्हि सेदेव भवति थलि। एवञ्च किं जातम्? अत्र कश्चन नियमः भारद्वाजमते नियमः। भारद्वाजमते नियमः कः? यदि रुदन्तधातुः भवति सः
थलि अनिट् भवति तासु नित्यानिट् भवति तर्हि इति एकम्। यदि अनुदन्तधातुः अस्ति तदा भारद्वाजमते इट् प्रवर्तते, पाणिनिमते इट् न प्रवर्तते, अभारद्वाजमते इट् न प्रवर्तते अजन्तत्वात्। अजन्तधातुः सर्वोऽपि थल्यनिट् इति तास्वथल्यनिटो नित्यमित्यनेन उच्यते। अजन्तधातुः सर्वोऽपि अनिट् नास्ति, केवलं रुदन्तधातुरेव अनिट् इत्युच्यते। स्पष्टं वा? रुदन्तधातुः भवति चेत् पाणिनिमतेऽपि नास्ति इडागमः, भारद्वाजमतेऽपि नास्ति इडागमः थलि। यदि अनुदन्तधातुः तदा भारद्वाजमते इडागमः भवति, पाणिनिमते इडागमः न भवति। स्पष्टं वा? इदानीं प्रकृते स्तु स्तु तृ स्तु श्रु श्रु इत्येते धातवः कीदृशाः धातवः? अनुदन्तधातवः। अनुदन्तधातवः इति कृत्वा अत्र किं भवेत् इत्युक्ते पाणिनिमते इडागमः अभूत्, भारद्वाजमते इडागमः भवेत् इति विकल्पः अत्रापि प्राप्नोति। परन्तु अत्र एतेषां धातूनां चतुर्णां थल्यपि इडागमो न भवति। अनुदन्तत्वेपि ऋतो भारद्वाजस्य इत्यनेन इडागमं वयं कर्तुं न प्रभवामः। किमर्थं न कर्तुं प्रभवामः इत्युक्ते तदेकम् अस्मिन् सूत्रे उक्तत्वात् इत्यपेक्षया अत्र उच्यते प्रथमं निषेधकाण्डस्य पाठात्। इडागमो न भवति इति विशिष्य आरभ्यते इति कृत्वा प्रथमं निषेधस्य प्राबल्यं वर्तते, अतः इडागमो न भवति इति एकं समाधानं वर्तते। पक्षान्तरमपि उक्तं, न्यासे एव पुनः पक्षद्वयं प्रदर्शितं। स्पष्टं वा? तदेव अत्र इष्यते नाम वाक्यं कथमस्ति अत्र, यः इति प्राप्नोति सोऽपि नेष्यते इत्यस्ति। सोऽपि नेष्यते न इष्यते। न इष्यते इत्यत्र इष्टिः का? इष्टेः स्वरूपं किम्? इष्टिः इत्युक्ते इष्टं, तस्य इष्टस्य स्वरूपं किम् इत्युक्ते प्रथमं निषेधकाण्डस्य पाठः एव इति एकं समाधानं। तदत्र न्यासे स्पष्टमुच्यते। अतः दुष्टोऽथ दुद्रोऽथ शुश्रोऽथ शुश्रोऽथ इत्यत्र पाणिनिमतेऽपि इडागमो न भवति, भारद्वाजमतेऽपि इडागमो न भवति। कृञः अशुल्कस्य इति वक्तव्यम्। इदानीं कृसृभृभु इति सूत्रे प्रथमं कृधातुः पठितः। सः कृधातुः कीदृशः कृधातुः ग्राह्यः इत्युक्ते असुक्कः कृधातुः ग्राह्यः। नाम असुक्कः कृधातुः इटन् न लभते इति वक्तव्यम्। असुक्कः नाम सुट् सुटा सहित नाम असुक्कः इत्युक्ते न विद्यते सुट्टु यस्य सः असुक्कः। अविद्यमानः सुट्टु यस्य सः असुक्कः एव वदन्। अविद्यमानः सुट्टु यस्य सः असुक्कः, यस्य सुडागमो नास्ति सः असुक्। सः असुक्कः कप्रत्ययं योजयामः चेत् शेषाद्विभाषा इत्यनेन। एवञ्च अत्र कृधातोः इडागमः सुडागमः विहितः। सम्परिभ्यां करोतो भूषणे इति सूत्राणि सन्ति। संस्कारः संस्कृतम् इत्यादिषु सर्वत्रापि सः सुडागमः अस्ति। परिभ्यां करोतो भूषणे इति एवम् अनन्तरं सूत्राणि सन्ति। एवञ्च यः कृधातुः एवंविधं सुटं न लभते तादृशः असुक्कधातुरेव अत्र अनिट् भवति इति वक्तव्यम्। यदि सः सुटं लभते तादृशधातुः अनिट् न भवति, सेडेव भवति। नाम एवं असुक्कस्यैव इडागम निषेधः भवति इति वक्तव्यम्। एवम् उच्यते तर्हि सुत्सहितस्य इडागमः सिद्ध्यति, तच्च शिष्टलक्ष्यसम्मतम्। अतः तत्सिद्ध्यर्थम् इदं वार्तिकं वक्तव्यम्। संचस्करिव इडागमः दृश्यते। संचस्करिव अत्रापि
सुडागमः अत्र अस्ति चस्का स्का इत्यत्र सकारः सुटा लब्धः ईष्यते एवं बुधो भारद्वाजस्य इत्यत्रापि यः रुदन्तः धातुः सः असुट्कः रुदन्तधातुः भवति चेदेव सः इटं न लभते इति वक्तव्यं भारद्वाजमतेनापि यदि सः ससुट्कधातुः तदा सः इटं लभते एव तर्हि अतः संचस्करिथा इति सिद्ध्यति तत्रापि इडागमः दृश्यते एतावत्पर्यन्तं काशिकामूलं सम्पन्नम् आमाम् चक्रुवा चक्रुमा इति सिद्धिः एवं भवति इत्युच्यते आम् एवं क्रादयः एव लिटि अनिटः इति नियमः क्रादयः एव लिटि अनिटः इति विपरीतनियमो नाशङ्कनीयः तदेव आदौ प्रतिज्ञातः लिट्येव क्रादयः अनिटः इति नियमः भवतु नियमः बहुधा भवितुमर्हति सन्दर्भमाश्रित्य अत्र एवमपि नियमसम्भवः अस्ति खलु लिट्येव क्रादयः अनिटः इति वदामः लिट्येव क्रादयः अनिटः इत्युच्यते तर्हि किं भवति अन्यत्र क्रादयः सेटः इति लभ्यते एवं सति सूत्रविरोधः अस्ति कृतलब्धक्रीतकुशलाः भृतो भूतो भावी इत्यादिषु कृतः भृतः इति पाणिनिनिर्देशाः सन्ति बहवः निर्देशाः तत्र इडागमः दृश्येत अत्र नियम यदि एवं नियमः आश्रयते तर्हि परन्तु तत्र नास्ति अतः तन्निर्देशानुसारम् अस्माभिः नियमः एवं कल्पनीयः क्रादय एव लिटि अनिटः इति न तु लिट्येव क्रादयः इति सः अन्यः विचारः मध्ये नाम लिट्येव क्रादयः अनिटः इत्येषु विपरीतनियमो नाशङ्कनीयः कृतलब्धक्रीतकुशलाः इति तमधीष्टो भृतो भूतो भावी इति वा निर्देशात् एतच्च इदं सम्पन्नम् इदं प्रकरणं सम्पन्नम् अनन्तरं प्रश्नः भवद्भिः नियमार्थः इत्युच्यते नियमार्थः नाम सिद्धे सत्यारभ्यमाणः इत्यपि भवद्भिः उक्तं केन सिद्ध्यति इति प्रश्नः केन पुनः तेषां विप्रच्छेदः सिद्ध्यति इति शङ्का करोत्यादयः एकाच इत्येव एकाच उपदेशः अन्दाज इत्येव यतः एकाचः इत्यत्र एकग्रहणं मास्तु इति पुनः पक्षः अस्ति अचः इत्येव अचः इत्येव भवतु एकाचः नाम किम् अच्कः धातुः एकाच भवति वा अचः इति कथनेनैव एकत्वं दृश्यते सः गच्छति इत्युक्ते एकः सः गच्छति इति वक्तव्यं रामं नम इत्युक्ते एकं रामं नम इति न भवति खलु रामम् इति कथनेनैव एकत्वं प्रतीयते अतः एकाचः इति मास्तु एकग्रहणं प्रत्याख्यायताम् इत्यपि पक्षः अस्ति सः पक्षः कौमुद्यां विचारितः अत्र न्यासे पदमञ्जर्यां च सः पक्षः न विचारितः कौमुद्यां विचारितः पुनः तस्य प्रत्याख्यानमपि शाखरे कृतम् तेषाम् प्रच्छेदसिद्धः एवं नाम इडागमो न भवति इति अस्ति
इडागमो न भवति इति कथनाय नाम निमित्तद्वयम् इडागमो न भवति इति वाक्यं तत्र निमित्तं द्वयं किं प्रथमं निमित्तम् अनुदात्तात् अनुदात्तत्वधर्मवान् यः धातुः तस्मात् परस्य बलाद्यार्थात्प्रत्ययस्य इडागमो न भवति तत्र इडागमनिषेधे निमित्तम् अनुदात्तत्वं तच्च कुत्र वर्तते प्रकृतौ वर्तते इति धातुः तदेव भृङ्विभ्यां विषये एव नास्ति भृङ्विभ्याम् अन्ये कृस्रुभ्रू इत्येतेषां विषये तदेव उच्यते भृङ्विभ्याम् अन्ये ये करोच्चादयः ते अनुदात्तोपदेशाः अतः तेषां यः इडागमप्रतिषेधः सः प्रकृत्याश्रये इडागमप्रतिषेधः प्रकृत्याश्रये प्रतिषेधः भृङ्विनोऽस्तु प्रत्ययाश्रयः तयोः उदात्तत्वात् स्पष्टं विञ्इत्यत्र उदात्तत्वमस्ति इति कृत्वा प्रकृत्याश्रयनिषेधः अत्र अस्ति इति वक्तुं न शक्यते अतः प्रत्ययाश्रयनिषेधः प्रत्ययाश्रयश्च कीदृशप्रत्ययः तत्र आश्रियते इत्युक्ते कित् प्रत्ययः आश्रियते एवम् नाम अत्र नियमः उच्यते अयं नियमः कीदृशः नियमः प्रकृत्याश्रयस्य नियमः वा प्रत्ययाश्रयस्य नियमः वा इत्युक्ते उभयस्यापि नियमः एवम् एवं प्रतिषेधस्य यः नियमः वेदितव्यः एवं नाम सर्वे धातवः सन्ति तेषां धातूनां मध्ये ये केवलं करोच्चादयः एते एव लिटि अनिटः भवन्ति एतदन्ये सर्वेपि सेटः इति ज्ञातव्यम् यावच्छिद्ये इत्युक्ते पृथक्कृत्य इत्यर्थः तदेव पृथक्कृत्य धातुसमुदायात् एतान् करोत्यादीन् पृथक्कृत्य एतेषामेव निषेधो भवति इति ज्ञातव्यम् इति चतुर्णाम् अन्येषां चतुर्णां विषये अग्रे पुनः पश्यते भ्रूयं प्रत्येव इदानीं भवर्था इति पुनः आरभ्यते भवर्था इति विषये भवर्था इति थल् विषये कथं भवति इति विचारः इदानीं प्रश्नः नियमार्थत्वं भवद्भिरुक्तं तत्तु यत्र अकित् प्रत्ययः वर्तते तत्र नोपपद्यते खलु श्रुकः किति इत्यनेन किमुच्यते कित् प्रत्यये परे उगन्तधातोः परस्य इडागमो न भवति इत्युच्यते थल् प्रत्ययः भवति तर्हि सः अकित् भवति इति कृत्वा तत्र श्रुकः किति इति सूत्रेण निषेधमेव कर्तुं न प्रभवामः अतः अत्र निषेधार्थमेव इदं सूत्रमस्ति इत्यङ्गीक्रियतां थल् विषये नियमार्थत्वं कथं वा वक्तुं शक्यते नियमार्थः नाम किं साधितं पूर्वं सिद्धे सत्यारभ्यमाणः इति साधितम् इदानीं थल् विषये सिद्धः नास्ति थल् विषये अकित्वमस्ति इति कृत्वा अकित्वे इडागमनिषेधः केनापि न सिद्ध्यति अतः थल् विषये प्रतिषेधः अनेनैव उच्यतां नियमार्थः इति कथं वा वक्तुं शक्यते इति प्रश्नः नियमार्थत्वं थल् विषये नोपपद्यते खलु इति प्रश्नः नियमो भवति यत्र प्रतिषेधः भवति तत्र नियमः भवति भृञः थलि इत् प्रतिषेधः भृञः थलि इत् प्रतिषेधः पदं ज्ञः इति एकं पदं थलि इति अन्यत् पदम् इत् प्रतिषेधः इति अन्यत् पदम्
इति प्रतिषेधः अत्र प्रतिषेधे एव अस्ति इत्युच्यता नियमः अत्र नास्ति खल्विषये कथम् इत्युक्ते तस्य हि नात्र प्रकृत्याश्रयः प्रतिषेधसिद्धः उदात्तत्वात् नापि प्रकृत्याश्रयः तलः कित्वाभावात् प्रकृत्याश्रयः प्रतिषेधः प्रत्ययाश्रयः प्रतिषेधः उभयमपि अत्र खल्विषये वक्तुं न शक्यते इति पुनः दृढं प्रदर्श्यते अनुदात्तत्वं तत्र निमित्तम् अस्य उदात्तत्वम् अस्ति प्रतिषेधार्थता एव युक्ता तस्मात् गुह्यं प्रति थलि इत्प्रतिषेधार्थता एव युक्ता नियमार्थता न संभवति वक्तुम् नास्ति इति कृत्वा अनन्तरम् उच्यते गुह्यः अपि विषये नियमार्थत्वम् उपपद्यते परन्तु प्रकारान्तरेण उपपद्यते इति वक्तव्यम् इत् प्रतिषेधः न सिद्ध्यति इति नास्ति इत् नाम इत् प्रतिषेधः अपि सिद्ध्यत्येव कथं सिद्ध्यति इत्युक्ते अनेनैव निषेधः अत्र प्रकृत्याश्रयः प्रतिषेधः नास्ति प्रत्ययाश्रयश्च प्रतिषेधो नास्ति इति कृत्वा अत्र इडागमः भवेदेव आम् भाषायां भवति वेदे न भवति नाम वेदे न भवति इति वेदे निषेधः वेदे प्रतिषेधः सिद्धः वेदे प्रतिषेधस्य सिद्धत्वात् एवं प्रतिषेधद्वारा सिद्धे पुनः आरभ्यमानः अत्र पाठः पुनः नियमार्थः भविष्यति सिद्धे सपि आरभ्यमानः नियमः इति सिद्धे सति आरभ्यमानः नियमः इत्युक्ते इदानीम् अत्र प्रतिषेधः सिद्धः कथं सिद्धः निपातनात् सिद्धः एवं निपातनात् प्रतिषेधे सिद्धे पुनः अत्र पाठः नियमार्थः नियमार्थत्वं साधितं खलु यदा नियमार्थत्वं साध्यते तदा प्रतिषेधार्थत्वं न भवति गृह्विषयेपि नियमार्थमेव भवति गृह्णः खल्विषयेपि गृह्विषयेपि इति न वक्तव्यं तावता पर्याप्तं नास्ति गृह्णः खल्विषयेपि नियमार्थत्वमेव इति वक्तव्यम् एवं कथनेन प्रतिषेधाभावः अत्र उच्यते प्रतिषेधार्थम् इति वक्तुं न शक्यते अतः अत्र नियमार्थत्वं सर्वत्रापि उपपद्यते इति एकान्त एषः एकान्तः नाम सिद्धान्तः इत्यर्थः
विज्ञायते इति एकान्तः एषः नाम सिद्धान्तः एषः। एतावत्पर्यन्तं नाम चतुर्णामपि नियमार्थत्वं साधितं। नियमार्थत्वद्वारा एतेषां चतुर्णामेव लिटि अनित्वम् अन्येषां धातूनां सेट्त्वम् इति व्यवस्था साधिता। प्रथमचतुर्णां व्यवस्था साधिता। इतः परम् अवशिष्टचतुर्णां व्यवस्था आरभ्यते। अत्र सोऽपि उद्धव भारद्वाजस्य इति इत्यस्मादपि नियमात् यः इति प्राप्नोति सोऽपि इति अपि द्वयमस्ति। अपि द्वयम् उद्धव भारद्वाजस्य इत्यस्मादपि नियमात् सोऽपि नाम अत्र अपि इति पठनात् तदेव आर्धधातुकलक्षणः अपि यः इत् नाम आर्धधातुकस्य बलादेः इति सूत्रेण प्राप्तः अपि इत् सः न भवति इति उच्यते अधिकतया उद्धव भारद्वाजस्य। इदानीं पूर्वम् अस्माभिः किं चिन्तितं क्रादिनियमद्वारा यः इडागमः प्राप्नोति सः न भवति इति एकं, भारद्वाजनियमद्वारा यः प्राप्नोति सः न भवति इत्येकम् इति उभयम्। इदानीमत्र तृतीयं योज्यते आर्धधातुकस्य बलादेः इति सूत्रेण यः इति प्राप्नोति सोऽपि न भवति अपिशब्दमहिम्ना इति ज्ञायते। न इष्यते सोऽपि न इष्यते इत्यत्र अपिशब्दमहिम्ना नाम त्रिभिः प्रकारैरपि विडागमः न भवति इति ज्ञायते। कथम् अनन्तरं विचारः कथं पुनः इष्यमाणोपि लभ्यते। अत्र मूले किमुक्तं मूले इत्युक्ते वार्तिके एव उक्तं। वार्तिके उक्तस्य अर्थः भाष्ये प्रकाशितः तस्य पठनम् अत्र काशिकायां कृतम्। इदानीं नेष्यते इति उक्तं। नेष्यते इत्यत्र इष्टं न वर्तते इत्यर्थः। इष्टं न इदानीम् इष्टं कथं ज्ञायते। निषेधकाण्डस्य आरम्भादिति समाधानं। निषेधकाण्डस्य आरम्भात् तदेव अत्र पठितम्। अग्रे तदेव विचारः आगच्छति। पुरस्तात् प्रतिषेधकाण्डस्य बलीयत्वात् पूर्वं प्रतिषेधकाण्डम् आरब्धमिति कृत्वा पूर्वं प्रतिषेधक చూడాలి పెరుగు ప్యాకెట్ తీసి తినేస్తుంది అది ఫ్రిడ్జ్లో प्रतिषेधकाण्डस्य प्रथमं प्रतिषेधः उच्यते इति कृत्वा प्रतिषेधः बलीयान् भवति इति तात्पर्यम्। प्रतिषेधः प्रथमम् उच्यते तर्हि प्रतिषेधः प्रबलः, विधिः प्रथमम् उच्यते तर्हि विधिः प्रबलः इति। नाम इदं हृदयज्ञानमिति वक्तव्यं तावदेव। तदेव अग्रे वक्ष्यते। न वृक्षश्चतुर्भ्यः शक्यम् एवम् अत्र प्रथमं नेत्वशीकृतिः इति सूत्राणि आरभ्य एकं प्रतिषेधकाण्डम् उक्तम्। अन्यदपि नविभ्यश्चतुर्भ्यः इत्यत्र अन्यत् प्रतिषेधकाण्डमुक्तम्। एवम् उभयं किमर्थं नेत्वशीकृतिः इत्यत्र यत् प्रतिषेधकाण्डं तत् सर्वमपि स्वीकृत्य नविभ्यश्चतुर्भ्यः इत्यत्रैव स्थाप्यतां, तत्रैव उच्यताम्। तदपि तदर्थम्। एवञ्च तत्र लाभः किं सिद्ध्यति। इदानीं नेड्वशीकृतिः इत्यत्र एकं नञ्पदमस्ति, नविभ्यश्चतुर्भ्यः इत्यत्र अन्यत् नञ्पदमस्ति। एवञ्च नञ्द्वयं नापेक्षितं खलु, एकमेव नञ् पर्याप्तम्। एकमेव पर्याप्तं खलु।
सौलभ्यं परन्तु किञ्चित् प्रयोजनं भवति सूत्रकारः तदेव उच्यते महता प्रयत्नेन सूत्राणि प्रणयति स्म तत्र एकेनापि वर्णेन अनर्थकेन किं पुनरीयता सूत्रेण इति अत्र सूत्रसङ्ख्यायाः प्राबल्यं यथा अस्ति तद्वदेव नाम पदस्यापि न न इति द्विवारम् उक्तं तस्यापि किञ्चित् प्रयोजनं एतावत्पर्यन्तं प्रश्नः निराजितः एवं प्रतिषेधकाण्डस्य नाम एकत्र स्थापनेन किञ्चित् लाघवमस्ति एवं लाघवमस्ति चेदपि तत् लाघवम् अनादृत्य गौरवं स्वीकृत्य प्रसङ्गद्वये निषेधकाण्डस्य पाठात् अस्मिन् प्रसङ्गे निषेधः प्रबलः इति सूत्रकाराणाम् आशयः अतः अत्र प्रतिषेधकाण्डमेव प्रबलमिति वक्तव्यम् स्पष्टं वा तस्य विवरणं तस्य विवरणं पुरस्तात् प्राबल्यं कथम् इत्युक्ते एवं लाघवम् अनादृत्य पूर्वं पाठनमेव कारणद्वयं नास्ति पुरस्तात् पाठः एकः अनन्तरं नाम अपाठः इति कारणद्वयं नास्ति एकमेव कारणं नवविद्यश्चतुर्भ्यः इत्यत्र तथा नास्ति इदानीं द्वितीयश्चतुर्भ्यः इति सूत्रसङ्ख्या एकवारं पश्यन्तु तच्च सूत्रं तत्र एकोनषष्टितमं सूत्रं तदेव एकोनषष्टितमं सूत्रम् इदानीं तदपि इत्प्रकरणे एव वर्तते इदानीं नेद्वशीकृति इत्यपि इत्प्रकरणे एव वर्तते इदानीम् इप्रकरणे एव सूत्रद्वयमस्ति निषेधसूत्रद्वयमस्ति केवल एकस्मिन् प्रकरणे निषेधद्वयसूत्रमस्ति नाम निषेधसूत्रद्वयमस्ति त्रयसूत्रमस्ति निषेधसूत्रद्वयमस्ति अस्ति एवं स्थिते इदानीं यत्किञ्चित् पूर्वं पठनीयं यत्किञ्चित् अनन्तरं पठनीयं नवविद्यश्चतुर्भ्यः इति पूर्वं भवतु नेद्वशित्कृति इति अनन्तरं वा भवतु अथवा नेद्वशित्कृति पूर्वं भवतु नवविद्यश्चतुर्भ्यः इति अनन्तरं वा भवतु इदानीं कथञ्चित् पाठे सति द्विवारं नञः पाठनं कर्तव्यं मध्ये विधानस्य सत्त्वात् नेद्वशीकृति नवविद्यश्चतुर्भ्यः इति सूत्रयोर्मध्ये बहूनि विधायकसूत्राणि सन्ति इति कृत्वा तत्र निषेधः वक्तव्यः अत्रापि निषेधः वक्तव्यः किं कुत्र उच्यते इति अन्यः विचारः किमपि कुत्रापि उच्यतां मध्ये बहूनि विधायकसूत्राणि सन्ति इति कृत्वा नाम द्विवारमपि नञः उच्चारणम् अपेक्षितम् परन्तु एवं गौरवं किमर्थम् आश्रयणीयं सर्वाणि विधिसूत्राणि एकत्र निषेधसूत्राणि एकत्र वक्तुं शक्यते सर्वाणि विधिसूत्राणि एकत्र वदामः इत्युक्ते नेद्वशीकृति इति अत्र पूर्वम् आनयामः तदेकम् अथवा नवविद्यश्चतुर्भ्यः इत्येव पूर्वं स्वीकृत्य तदपि नेद्वशीकृति इति सूत्रसङ्ख्यासु स्थापयामः इदं वा तत्र योजयितुं शक्यते तद्वा अत्र योजयितुं शक्यते कथञ्चित् भवितुमर्हति इदानीं नाम एवं नाम लाघवम् उभयत्रापि अस्ति लाघवम् इत्युक्ते एकं नञ्पदम् अपेक्षितम् एकञ्च नञ्पदं कथं सिद्ध्यति नेद्वशीकृति इत्यस्य नवविद्यश्चतुर्भ्यः इति सूत्रे अपकर्षणेनापि सिद्ध्यति अथवा नवविद्यश्चतुर्भ्यः इत्यस्य नेद्वशीकृति इति सूत्रे अपकर्षणेनापि सिद्ध्यति नाम एकत्र उच्चार्यते चेत् नाम किञ्चित् किं लाघवमस्ति एकत्र सूत्रे नाम निषेधसूत्रे प्रसङ्गे एकत्र प्रसङ्गे निषेधसूत्राणि विधिसूत्राणि उच्यन्ते तर्हि लाघवं भवति एवं विधं लाघवम् अनादृत्य
नाम पूर्वमेव निषेधकाण्डस्य गौरवमपि नाम लाघवम् अनादृत्य गौरवम् आश्रयिता सूत्रकारेण अत्र किं वक्तुमिष्यते इत्युक्ते निषेधः प्रबलः इति वक्तुमिष्यते। अस्मिन् प्रकरणे निषेधः प्रबलः अतः अस्मिन् प्रकरणे नाम तुष्टोऽथ इत्यादिषु कथञ्चिदपि इडागमः न भवति निषेधकाण्डस्य प्राबल्यात्। अत्र पङ्क्तिः पठ्यतां पूर्वम् अत्र न्यासपङ्क्तिः पठ्यतां तदनन्तरम् उच्यताम्। कारणद्वयमिति भवद्भिः उच्यते। पूर्वं पाठनमेकं नाम द्वयोः स्थलयोः पाठनम् अन्यत् द्वयमिति भवद्भिः उच्यते। भवतु द्वयोः पाठनमेकं उभाभ्यामपि इष्टिः अस्ति इति स्वीक्रियताम्। इदानीं नेष्यते इत्यत्र इष्टिः ज्ञातव्या। इष्टिः कथं ज्ञायते इत्युक्ते एताभ्याम् उभाभ्यां ज्ञायते, उभाभ्यामपि ज्ञायते। ताच्छील्यकः कवेव नास्ति, अताच्छील्यकः अपि क्यप् अस्ति इति साधयितुम् एकम् उक्तम्। अन्यदपि उक्तम्। अन्यत् किं विचारितम्? तदेव तत्र किम् इत्युक्ते तदेव अताच्छीलिकः क्यप्। इदानीम् अग्रे क्यप् ताच्छीलिकः क्यप् अस्ति, अत्र अताच्छीलिकः इति विचारितम्। अन्यदपि बहु किञ्चित् विचारितम्, इदानीं न स्मर्यते, तत्र पुनः द्रष्टव्यं। सर्वमेवमेव भवति। इदानीं तद् अग्रिमकक्षायां तदपि दृष्ट्वा तेन साकं योजनं कृत्वा पश्यामः। तस्य प्रयोजनम् इन्मात्रस्य अनाश्रितविशेषविधानात् अनाश्रितविशेषविधानस्य प्रतिषेधो विज्ञायते। नाम इन्मात्रस्य अनाश्रितविशेषविधानं नाम इन्मात्रं यदस्ति तस्य किमपि अनाश्रित्यापि प्रतिषेधः प्रबलः इति ज्ञानार्थम्। केनचित् सूत्रेण अत्र इडागमः भवति चेदपि अत्र विशिष्य प्रतिषेधः प्रबलो भवति इति वक्तुम् चेत् अस्तु, वयम् अग्रिमकक्षायां गच्छामः। इदानीं मम अन्या काचित् दूरवाणी आगता। क्षम्यताम्, अग्रिमकक्षा पुनः सोमवासरे 3:00 एव। नमो नमः। नमस्ते। वयम् अग्रिमकक्षायां प्रश्नान् द्रक्ष्यामः। इदानीं मास्तु, क्षम्यताम्। नमस्ते जानकारी। नमस्ते नमस्ते తల్లి చెప్పు ఇంకా రాలేదు, వస్తున్నాం ఒక్క నిమిషం. ఇప్పుడే లేచింది అమ్మ. ఆవిడ పడుకుంది. ఇది ఫ్రిడ్జ్ నుంచి పెరుగు ప్యాకెట్ తీసేసి మొత్తం కొరికేసి ఇల్లంతా కొరికిపోతుంది. దానికి ఫ్రిడ్జ్లో పెరుగు ప్యాకెట్ ఎక్కడ